श्री गणेशाय नमः। अथ श्री अमोघ शिवकवच स्तोत्र विनियोगः। अस्य श्री शिवकवच स्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्री सदाशिवरुद्रो देवता, ह्रीं शक्तिः, वं कीलकं, श्रीं ह्रीं क्लीं बीजं, श्री सदाशिवप्रीत्यर्थे शिवकवच स्तोत्रजपे विनियोगः। ऋष्यादिन्यासः। ॐ ब्रह्मऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्री सदाशिव रुद्रदेवताय नमः हृदि, ह्रीं शक्तये नमः पादयोः, वं कीलकाय नमः नाभौ, श्रीं ह्रीं क्लीमिति बीजाय नमः गुह्ये, विनियोगाय नमः सर्वांगे। अथ करन्यासः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ ह्रीं रां सर्वशक्तिधाम्ने ईशानात्मने अङ्गुष्ठाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने तर्जनीभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ मं रूं अनादिशक्तिधाम्ने अघोरात्मने मध्यमाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ शीं ह्रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनामिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने कनिष्ठिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ यं रः अनादिशक्तिधाम्ने सर्वात्मने करतलकरपृष्ठाभ्यां नमः। हृदयाद्यङ्गन्यासः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ ह्रीं रां सर्वशक्तिधाम्ने ईशानात्मने हृदयाय नमः। ॐ नमो भगवते ज्वलज्वालामालिने ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने शिरसे स्वाहा। ॐ नमो भगवते ज्वलज्वालामालिने ॐ मं रूं अनादिशक्तिधाम्ने अघोरात्मने शिखायै वषट्। ॐ नमो भगवते ज्वलज्वालामालिने ॐ शीं ह्रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने कवचाय हों। ॐ नमो भगवते ज्वलज्वालामालिने ॐ वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने नेत्रत्रयाय वषट्। ॐ नमो भगवते ज्वलज्वालामालिने ॐ अं रः अनादिशक्तिधाम्ने सर्वात्मने अस्त्राय फट्। अथ ध्यानं। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमप्युग्रं वन्दे शम्भुमुमापतिं। रुद्राक्षकङ्कणलसत्करदण्डयुग्मः पालान्तरालसितभस्म धृतत्रिपुण्डः पञ्चाक्षरं परिपठन् वरमन्त्रराजं ध्यायन् सदा पशुपतिं शरणं व्रजेथाः। अतः परं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। अथ कवचं। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिन्मीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्युतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं। कुठारवेदाङ्कुशपाशशूलौ कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः। वेदाभयिष्टाङ्कुशटङ्कपाशौ कपालढक्काक्षशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान्माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्याद्दथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटे धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेऽवतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनात्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मान्निषण्णं। मामव्ययः पातु शिवः शयानं। मार्गेषु मां रक्षतु नीलकण्ठः। शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः स्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहरक्षवृकादिहिंस्रांस् सन्त्रासयत्वीशधनुः पिनाकम्। दुःस्वप्न दुःशकुन दुर्गतिर्दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि। उत्पाततापो विषभीतिमसद्ग्रहार्ति व्याधींश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निराममाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निःसङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्य शुद्ध बुद्ध परिपूर्ण सच्चिदानन्दाद्वयाय परमशांत प्रकाश तेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पांत भैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरू शूलचाप बाण गदा शक्ति भिंडिपाल तोमर मुसल मुदगर पट्टिश परशु परिघ भुषुंडी शतघ्नी चक्राद्यायुध भीषणकर सहस्र मुखदंष्ट्रा कराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेंद्र कुंडल नागेंद्रहार नागेंद्र वलय नागेंद्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रूनुच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्ड वेताल मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय माम भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुत्रिभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय। त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच। इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातेर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच। इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतो स्पृशत् गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ भस्म प्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव स्त्रिया तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः सितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्काविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पैत्र्यं गोप्तापि पृथिवीमिमाम् इति भद्रायुषं सम्यग् अनुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। श्री साम्ब सदाशिवार्पणमस्तु। अथ कवचम्। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिन्मीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययं हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। स कालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्युतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं। कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान्दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः। वेदाभयिष्टाङ्कुशटङ्कपाश कपालढक्काक्षशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान्माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्याद्दथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटिधूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेऽवतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनात्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मान्निषण्णं मामव्ययः पातु शिवः शयानं। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः स्फुट्टाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहरक्षवृकादिहिंस्रांस् सन्त्रासयत्वीशधनुः पिनाकं। दुःस्वप्नदुःशकुन्दुर्गतिर्दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि। उत्पाततापो विषभीतिमसद्ग्रहार्ति व्याधीश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय। सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निराममाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निःसङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्य शुद्ध बुद्ध परिपूर्ण सच्चिदानन्दाद्वयाय परमशान्त प्रकाश तेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पांत भैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरू शूलचाप बाण गदा शक्ति भिंडिपाल तोमर मुसल मुदगर पट्टिश परशु परिघ भुषुंडी शतघ्नी चक्राद्यायुध भीषणकर सहस्र मुखदंष्ट्रा कराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेंद्र कुंडल नागेंद्रहार नागेंद्र वलय नागेंद्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रूनुच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्ड वेताल मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय माम भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुत्रिभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातेर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतो स्पृशत् गजानां षट्सहस्रस्य। द्विगुणं च बलं ददौ। भस्मप्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव स्त्रिया। तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम्। एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः। शितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं सौषद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्काविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पैत्र्यं गोप्तापि पृथिवीमिमाम्। इति भद्रायुषं सम्यग् अनुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। श्री साम्ब सदाशिवार्पणमस्तु। अथ कवचम्। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिन्मीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः। जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम्। अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः। षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरि लीलः। स कालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्युतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं। कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः। वेदाभयिष्टाङ्कुशटङ्कपाशौ कपालढक्काक्षशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान्माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्याद्दथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः। कपोलमप्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो। जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः। पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा। मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं। पायात्कटिधूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो। जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात्। पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादिया मे। मां मध्ययामेवतु वामदेवः। त्र्यम्बकः पातु तृतीयया मे। वृषध्वजः पातु दिनात्यया मे। पायान्निषादौ शशिशेखरो मां। गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने। मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां। स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां। सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः। पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मान्निषण्णं। मामव्ययः पातु शिवः शयानं। मार्गेषु मां रक्षतु नीलकण्ठः। शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे। पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः। स्फुट्टाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवारो। महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ। सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां। छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहरक्षवृकादिहिंस्रांस् सन्त्रासयत्वीशधनुः पिनाकं। दुःस्वप्नदुःशकुन्दुर्गतिर्दौर्मनस्य। दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि। उत्पाततापो विषभीतिमसद्ग्रहार्ति। व्याधीश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निराममाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निःसङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्य शुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्त प्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरू शूलचाप बाण। गदाशक्ति भिण्डिपाल तोमर मुसल मुदगर पट्टिश परशु परिघ भुषुण्डी शतघ्नी चक्राद्यायुध भीषणकर सहस्र मुखदंष्ट्राकराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेन्द्र कुंडल नागेन्द्रहार नागेन्द्र वलय नागेन्द्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रूनुच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्डवेताल मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय मां भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुत्रिभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय त्र्यंबक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधा प्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातेर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतो स्पृशत् गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ भस्म प्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः सितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम् अस्य शङ्खस्य निह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः खड्गशङ्काविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पैत्र्यं गोप्तापि पृथिवीमिमाम् इति भद्रायुषं सम्यग् अनुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। श्री साम्ब सदाशिवार्पणमस्तु। अथ कवचम्। ऋषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिन्मीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। स कालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्युतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं। कुठारवेदाङ्कुशपाशशूलौ कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः। वेदाभयिष्टाङ्कुशटङ्कपाशौ कपालढक्काक्षशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान्माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्याद्दथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटे धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेऽवतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनात्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने। मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां। स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां। सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः। पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मान्निषण्णं। मामव्ययः पातु शिवः शयानं। मार्गेषु मां रक्षतु नीलकण्ठः। शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः। स्फुट्टाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार। महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ। सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां। छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहरक्षवृकादिहिंस्रांस् सन्त्रासयत्वीशधनुः पिनाकम्। दुःस्वप्न दुःशकुन दुर्गतिर्दौर्मनस्य। दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि। उत्पाततापो विषभीतिमसद्ग्रहार्ति। व्याधीश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निराममाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निःसङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्य शुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्त प्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरू शूलचाप बाण गदा शक्ति भिंडिपाल तोमर मुसल मुदगर पट्टिश परशु परिघ भुषुंडी शतघ्नी चक्राद्यायुध भीषणकर सहस्र मुखदंष्ट्रा कराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेंद्र कुंडल नागेंद्रहार नागेंद्र वलय नागेंद्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रूनुच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्डवेताल। मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय माम भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुत्तृड्भ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातेर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतो स्पृशत् गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ भस्म प्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रः शुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः सितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्काविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पैत्र्यं गोप्तापि पृथिवीमिमाम् इति भद्रायुषं सम्यग् अनुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। श्री साम्ब सदाशिवार्पणमस्तु। अथ कवचम्। ऋषभ उवाच नमस्कृत्य महादेवं विश्वव्यापिन्मीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययं हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदान्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योऽपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्युतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं। कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः। वेदाभयिष्टाङ्कुशटङ्कपाशौ कपालढक्काक्षशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतान् माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान् मम चन्द्रमौलिर्भालं ममाव्याद्दथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान् मम धर्मबाहुर्वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान् मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटे धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेऽवतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनात्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मान्निषण्णं मामव्ययः पातु शिवः शयानं। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः स्फुट्टाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवारो महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्। ज्वलत्त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहरक्षवृकादिहिंस्रांस् सन्त्रासयत्वीशधनुः पिनाकं दुःस्वप्न दुर्गतिर्दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि उत्पाततापो विषभीतिमसद्ग्रहार्ति व्याधीश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगद्भयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभासाय निर्गुणाय निरुपमाय निरूपाय निराभासाय निराममाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निःसङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्य शुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्त प्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वांग खड्गचर्म पाशांकुश डमरू शूलचाप बाण गदाशक्ति भिंडिपाल तोमर मुसल मुदगर पट्टिश परशु परिघ भुषुंडी शतघ्नी चक्राद्यायुध भीषणकर सहस्र मुखदंष्ट्रा कराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेंद्र कुंडल नागेंद्रहार नागेंद्र वलय नागेंद्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभय अपमृत्युभयं नाशय नाशय रोगभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रूनुच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्डवेताल मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय मां भयं कुरु कुरु वित्रस्तं मामाश्वासयाश्वासय नरकभयान् मामुद्धारयोद्धारय सञ्जीवय सञ्जीवय क्षुत्रिभ्यां मामाप्याययाप्यायय दुःखातुरं मामानन्दयानन्दय शिवकवचेन मामाच्छादयाच्छादय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातिर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं। पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतोऽस्पृशत्। गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ। भस्म प्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः। स राजपुत्रः शुशुभे शरदर्क इव श्रिया। तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम्। एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः। सितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं। स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्काविमौ दिव्यौ परसैन्यविनाशिनौ। आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पैत्र्यं गोप्तापि पृथिवीमिमाम्। इति भद्रायुषं सम्यग् अनुशास्य समात्रिकं। ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। श्री साम्ब सदाशिवार्पणमस्तु।